क्षमस्व भगवत्यम्ब क्षमाशीले परात्परे शुद्धसत्त्वस्वरूपे च कोपादि परिवर्जिते। उपमे सर्वसाध्वीनां देवीनां देवपूजिते त्वया विना जगत्सर्वं मृततुल्यं च निष्फलम्। सर्वसम्पत्स्वरूपा त्वं सर्वेषां सर्वरूपिणी रासेश्वर्यधिदेवी त्वं त्वत्कला सर्वयोषितः। कैलासे पार्वती त्वं च क्षीरोधे सिन्धुकन्यका स्वर्गे च स्वर्गलक्ष्मीस्त्वं मर्त्यलक्ष्मीश्च भूतले। वैकुण्ठे च महालक्ष्मी देवदेवी सरस्वती गङ्गा च तुलसी त्वं च सावित्री ब्रह्मलोकतः। कृष्णप्रिया त्वं भाण्डीरे चन्द्रा चन्दनकानने विरजा चम्पकवने शतशृङ्गे च सुन्दरी। पद्मावती पद्मवने मालती मालतीवने कुन्ददन्ती कुन्दवने सुशीला केतकीवने। कदम्बमाला त्वं देवी कदम्बकाननेऽपि च राजलक्ष्मीः राजगेहे गृहलक्ष्मी गृहे गृहे। इत्युक्त्वा देवता सर्वाः मुनयो मनवस्थता रुरुदुर्नम्रवदना शुष्ककण्ठोष्ठतालुका। इति लक्ष्मीस्तवं पुण्यं सर्वदेवैः कृतं शुभम्। यः पठेत् प्रातरुत्थाय स वै सर्वं लभेद् ध्रुवम्।